नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे 25-26 वित्तवर्षयोः 41 कोटि रूप्यकाणाम् अलङ्कारमत्स्यसम्पदः निर्याताः सन्ति। उद्देशं 700 संख्याः शुद्धजलमत्स्याः 300 संख्याः समुद्रजलमत्स्याः च भारतराष्ट्रे अलङ्कारमत्स्यविपण्याम् अन्तर्भवन्ति। अमेरिका, इटली, फ्रांस्, कुवैत्, खत्तर्, इस्रायेल् प्रभृतिषु राष्ट्रेषु एव प्रधानतया निर्यातं कुर्वन्ति। दशवर्षाभ्यन्तरे मत्स्यसम्बन्धि अक्वेरिया व्यापारं 300 कोटि रूप्यकरूपेण प्रवर्धितमस्ति। निर्यातमेखलायां च 64% वर्धना रेखाङ्किता च। अलङ्कारमत्स्यस्य निर्यातमेखलायाः प्रोत्साहनार्थं केन्द्रसर्वकारस्य प्रधानमन्त्री मत्स्यसम्पदयोजना इति पद्धतिः प्रवृत्तिपथे अस्ति च। अस्मिन् वित्तवर्षे जनवरी-मार्च् मासेषु बैंक ऑफ बरोडा, बैंक ऑफ इंडिया वित्तालयोः वर्धितं लाभविहितं रेखाङ्कितं स्तः। बैंक ऑफ बरोडा वित्तालयस्य 16,600 कोटि रूप्यकाणां लाभः, बैंक ऑफ इंडिया वित्तालयस्य 15,200 कोटि रूप्यकाणां लाभश्च वित्तालय अधिकृताः ज्ञातवन्तः सन्ति। बैंक ऑफ बरोडा वित्तालयस्य लाभवर्धना 11.2%, बैंक ऑफ इंडिया वित्तालयस्य 14.85% च भवति। धन्यवादः।